दशकं 16. नारायणाखिलगुरु भगवन्नमस्ते. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. श्री हरये नमः. दक्षो विरिञ्च तनयोत मनोस्तनूजा लब्ध्वा प्रसूतिमिह षोडश चापकन्याः. धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहामभिर्भुजि सतीं गिरिशे त्वदंशे. मूर्तेर्यधर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं. यज्जन्मनि प्रमुदिता कृततूर्यघोषा पुष्पोत्करान् प्रभवृषुर्नुनुवुस्सुरौगाः. दैत्यं सहस्रकवचं कवचैर्परीतं साहस्रवत्सरतपःसमराभिलव्यैः. पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम्. अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् पदरिकाश्रममध्यवासीः. शक्रोत ते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारं. कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्ष विशिखैर्विगसद्विलासैः. विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां बीधस्वयात जगदे मृतु हासभाजा. भीत्यालमङ्गज वसन्तसुराङ्गनावो मन्मानसं विहजुषुध्वमिति ब्रुवाणः. त्वं विस्वयेन परितस्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः. सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः. तत्तां त्वया च जगृहुस्त्रपयैव सर्व स्वर्वासि गर्वशमनीं पुनरुर्वशीं तां. दृष्ट्वोर्वशीं तव कथां च निशम्य शक्र पर्याकुलो जनिभवन्महिमावमर्शात्. एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव. दक्षस्तु धातुरतिलालनयारजोऽन्धो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्. येन व्यरुन्धसभवत्तनुमेव शर्वं यज्ञे च वैरभिषुणे स्वसुतां व्यमानीत्. कृद्देशमर्दितमकः तु शीर्षः देवप्रसादितः राधतलब्धजीवः. त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्त्वं प्रशान्ति करपाहि मरुत्पुरेश. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला. बोधे भक्तिपते तवाप्युचितता मायन्ति किं तावता. क्लिष्ट्वा तर्कपते परं तव वपुर्ब्रह्माख्यमन्ये पुनः. चिद्धात्रत्वमृते विचिन्त्य बहुभिर्सिद्ध्यन्ति जन्मान्तरैः. त्वद्भक्तिस्तु कथारसामृतजने निर्मग्नेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेश। तस्तन्वती सद्यसिद्धिकरी जयत्ययि विभो सैवासु मे त्वत्पद प्रेम प्रौढिरसाद्रधातृततरं वातालयादीश्वर। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला बोधे भक्तिपते तवाप्युचितता मायन्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वपुर्ब्रह्माख्यमन्ये पुनः चिद्धात्रत्वमृते विचिन्त्य बहुभिर्सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतजने निर्मग्नेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेश तस्तन्वती सद्यसिद्धिकरी जयत्ययि विभो सैवासु मे त्वत्पद प्रेम प्रौढिरसाद्रधातृततरं वातालयादीश्वर। गोपिका जीवनस्मरणं गोविन्द गोविन्द।